श्रीलिता अष्टोत्तरशितनामावलि रजताचलशृङ्गाग्रमध्यस्थायै नमः हिमाचलमहावंशपावनायै नमः शङ्करार्धाङ्गसौन्दर्यशरीरायै नमः लसन्मरकतस्वच्छविग्रहायै नमः महातिशयसौन्दर्यलावण्यायै नमः शशाङ्कशेखरप्राणवल्लभायै नमः सदा पञ्चदशात्मैक्यस्वरूपायै नमः वज्रमाणिक्यखटककिरीटायै नमः कस्तूरीतिलकोल्लासिनिटलायै नमः भस्मरेखाङ्कितलसन्मस्तकायै नमः विकचाम्बोरुहदलोचनायै नमः चरच्चाम्पेयपुष्पावनासिकायै नमः लसत्काञ्चनताटाङ्कयुगलायै नमः मणिदर्पणसङ्काशकपोलायै नमः ताम्बूलपूरितस्मेरवदनाय नमः सुपक्वद्वाडिमीबीजरतनायै नमः कम्बुपूगसमुच्छाय कन्दरायै नमः स्थूलमुक्ताफलोदारसुहाराय नमः गिरीशबद्धमाङ्गल्यमङ्गलायै नमः पद्मपाशाङ्कुशलसत्कराब्जाय नमः पद्मकैरवमन्दारसुमालिन्यै नमः सुवर्णकुम्भयुग्मावसुकुचाय नमः रमणीयचतुर्बाहुसंयुक्तायै नमः कनकाङ्गदकेयूरभूषितायै नमः बृहत्सौवर्णसौन्दर्यवसनायै नमः बृहन्नितम्बविलसज्जगनायै नमः सौभाग्यजातशृङ्गारमध्यमायै नमः दिव्यभूषणसन्दोहारञ्जितायै नमः पारिजातकुणादिक्यपादाभ्यायै नमः सुपद्मरागसङ्काशचरणायै नमः कामकोटिमहापद्मपीठस्थायै नमः श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमः सचामररमावाणि विराजितायै नमः भक्तरक्षणदाक्षिण्यकटाक्षायै नमः भूतेशलिङ्गनोद्भूतफूलकाङ्गै नमः अनङ्गजनकापाङ्गवीक्षणायै नमः ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमः सचिमुख्यमरावधूसेवितायै नमः

चिदग्निगुण्डसम्भूतसुदेहायै नमः शशाङ्कण्डसंयुक्तमकुटाय नमः मत्तहंसवधूमन्दगमनाय नमः वन्दारुजनसन्दोहवन्दितायै नमः अन्तर्मुखजनानन्दफलदायै नमः पतिव्रताङ्गनाभीष्टफलदायै नमः अव्याजकरुणापूरपूरितायै नमः नितान्तसजिदानन्दसंयुक्तायै नमः षष्ठसूर्यसंयुक्तप्रकाशायै नमः रत्नचिन्तामणिगृहमध्यस्थायै नमः हानिवृद्धिगुणाधिक्यरहितायै नमः महापद्माटविमध्यनिवासायै नमः जाटस्वप्नसुशिष्टानां साक्षीभूत्यै नमः महापापौगतापानां विनाशिन्यै नमः दुष्टाभीतिमहाभीतिभञ्जनायै नमः समस्तदेवदनुजप्रेरकायै नमः समस्तहृदयाम्बोजनिलयायै नमः अनाहतमहापद्ममन्दिराय नमः सहस्रारसरोजातवासितायै नमः पुनरावृत्तिरहितपुरस्ताय नमः वाणी गायत्री सावित्रीसन्नुतायै नमः रमा नमः लोपामुदार्चितश्रीमच्छरणाय नमः सहस्ररतिसौन्दर्यशरीराय नमः भावनामात्रसन्तुष्टहृदयायै नमः सत्यसम्पूर्णविज्ञानसिद्धिदायै नमः श्रीलोचनकृतोल्लासफलदायै नमः श्रीसुधाब्धिमणिद्वीपमद्यगायै नमः दक्षाध्वर विनिर्भेदसाधनायै नमः श्रीनाथसोदरीभूतशोभितायै नमः चन्द्रशेखरभक्तार्तिभञ्जनायै नमः सर्वोपाधिविनुर्मुक्तचैतन्यायै नमः नाम नमः

रक्ताक्षरक्तजिह्वादिशिक्षणाय नमः अब्रकेशमहोत्साहकारणायै नमः महेशयुक्तनटनतत्पराय नमः निजपुतृमुखाम्बोजचिन्तनायै नमः वृषपद्वचविज्ञानभावनायै नमः जन्ममृत्युजरारोगभञ्जनायै नमः विधेयमुक्तविज्ञानसिद्धिदायै नमः कामक्रोधादिषड्वर्गनाशनायै नमः राजराजार्चितपदसरोजायै नमः सर्ववेदान्तसंसिद्धसुतत्वाय नमः श्रीवीरभक्तविज्ञाननिदानाय नमः अशेषदुष्टधनुजसूदनाय नमः साक्षात् श्रीदक्षिणामूर्तिमनोज्ञाय नमः हयमेदाग्रसम्पूज्यमहिमायै नमः दक्षप्रजापतिसुतावेषाढ्यायै नमः सुमबानेक्षु कोदण्डमण्डितायै नमः नित्ययौवनमाङ्गल्यमङ्गलायै नमः महादेवसमायुक्तशरीरायै नमः महादेवरसौत्सुक्यमहादेव्यै नमः